कुचौ सद्यस्विद्यत् कुचौ सद्यस्विद्यत् तटघटित तटघटित कूर्पासभिधुरौ कूर्पासभिधुरौ कषन्तौ दोर्मूले कषन्तौर्दोर्मूले कनककलशाभौ कलयता कनककलशाभौ कलयता तव त्रातुं भङ्गात् तव त्रातुं भङ्गाद् अलमिति वलग्नम् अलमिति वलग्नं तनुभुवा तनुभुवा त्रिधानद्धं देवी त्रिधानद्धं देवी त्रिवळिलवळि त्रिवळिलवळि वल्लिभिरिव वल्लिभिरिव त्रिवळिलवळि वल्लिभिरिव त्रिवळिलवळि वल्लिभिरिव गुरुस्त्वं विस्तारं गुरुत्वं विस्तारं क्षितिधरपति क्षितिधरपतिः पार्वतीनिजात् पार्वतीनिजात् नितम्बात् आचिध्य नितम्बाद् आचिध्य त्वयि हरणरूपेण निधदे त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णो अतस्ते विस्तीर्णो गुरुरयमशेषम् गुरुरयमशेषां वसुमतीं वसुमतीं नितम्बप्राग्भारः नितम्बप्राग्भारः स्थगयति लघुत्वं नयति च स्थगयति लघुत्वं नयति च